सुन्दरो वृद्धश्रवाः शवस्ति नः पूखा विश्ववेदाः शवस्ति नस्तार्क्षो आरिष्ठानेमिः स्वस्ति नो बृहत्पतिर्दधातु परेखादसभा मारुताः वृष्णिमाताराः शुभाञ्जापानो अविदधे खूजगमायाः अग्निर्जिह्वा मानवाः सूरचक्षासु अभिषवे नो देवा अवसागमान्निह भद्रान् कर्णेभिः शृणुयाम देवा भद्रान् पश्येम क्षभिर्जयतराः स्थिरैरङ्गैर्तुष्टो वाग्गोसस्तनूभिर्व्यासे महिदे वाहिताञ्जदायोः हतामिन्नो शारदो अन्तिदेवाजतरा नश्यकरा जरासन्तानूनां पुतरासो जतरा पितरो भावान्तिमानो मदयारेरिखता युर्गान्तोः आदित्यौरादितिरान्तरिक्षमादितिर् माता स पिता अपुतराः विषवे देवा आदितिः पञ्चजना आदितिर्जातमादितिर्जनितवामाद्यौः शान्तिरान्तरिक्षगो शान्तिः अप्रथाभि शान्तिरापः शान्तिरोखधयः शान्तिः बाणसपातायाः शान्तिर्विषवे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि जतो यतः समीहसे ततो नु अभयन् कुरु षण्णः कुरु प्रजाभ्यो भयन्नः पशुभ्यः शान्ति शान्ति शान्ति। त्र्यंबकेश्वर महादेव की जय।